श्री ऋणहर्तृगणेशस्तोत्रम् अस्य श्री ऋणहर्तृगणपतिस्तोत्रमहामन्त्रस्य सदाशिवऋषिः अनुष्टुप्छन्दः श्रीरुणहर्तृगणपतिर्देवता ग्लौं बीजं गत् शक्तिः गं केलहं मम सकलऋणनाशने जपे विनियोगः ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम् स्तोत्रं वृष्ट्यादौ ब्रह्मणा सम्यक् पूजितफलसिद्धये सदैव पुत्रः ऋणनासं करोतु मे त्रिपुरस्य वधात् पूर्वं सम्भुणा सम्यगर्चितः सदैव पुत्रः ऋणनासं करोतु मे हिरण्यकशिवाब्दीनां वधार्ते विष्णुनाचितः सदैव पार्वतीपुत्रः ऋणनासं करोतु मे महिषस्य वदे देव्या गणना तत् प्रपूजितः सदैव पार्वतीपुत्रः ऋणनासं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती ऋणनासं करोतु मे भास्करेण गणेशो हि पूजितश्च विच्छिद्य सदैव पार्वती ऋणनासं करोतु मे ससिना कान्दिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनासं करोतु मे पालनाय स्वतपसं विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनासं करोतु मे इदं ऋणहरस्तोत्रं धीव्रदारिद्र्यनाशनम् एकवारं पटेन्नित्यं वर्षमेकं समाहितः दारिद्र्यदा मृणान्मुक्त कुबेरसम्पदं व्रजेन् पठन्तोयं महामन्त्रसार्थपञ्चदशाक्षरः ॐ गणेशऋणं चिन्दिवरेण्यं हों नमः पट् इमं मन्त्रं पटे दन्ते तदश्च एकविंशतिसंख्याभिक्पुरश्चरणमीरितम् सहस्रावर्तनात् सम्यक् सन्मा प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसंख्याभिक्पुरश्चरणमीरितम् लक्ष्मावर्तनात् संशयग् वाञ्छितं फलमाप्नुयात् भूत प्रेत पिशाण नाशनम संप्रति मात्र